अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसि चेत् तन्मनस्ते माता बुद्धिश्च नादना तत्किं कर्माणि घोरे मां नयो जायसि केशवः। व्यामिश्रेणववाक्येन बुद्धिं मोहवशीव मे तदेकमादनिश्चित्य येन श्रेयोऽहमाप्नुयुम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विधा निष्ठा पुरा प्रोक्ता मया नगा धनयोगेन सङ्ख्यानां कर्मयोगेन योगिनाम्। न कर्म नामनारम्भान् नैष्कर्म्यं पुरुषो श्नुते न च संन्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चिच्छनमपि जातो तिष्ठत्य कर्म कृत कार्यते ह्यवशः कर्मा सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियाथर्वणि मूढात्मा नित्याचारस उच्यते। यास्तु इन्द्रियाणि मनसा नियम्य भवत्यर्जुन कर्मेन्द्रिये कर्मयोगम् असक्ता सविशिष्टये। यज्ञात् कर्मणो न्यत्र लोकोऽयं कर्म बन्धनः तथार्थं कर्म कौन्तेय मुक्ता सङ्गसमाचर। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीर यात्रापि च ते न प्रसिद्ध्ये ह्यकर्मणः। हरे कृष्ण सह यतन्य प्रजाशिष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्वद्यम् एष वो विष्ट कामर्क। स्टार्ट। हरे कृष्ण देवान् भावयता नेना ते देवा भावयन्तु वः परस्परं भावयन्तु श्रिया परम अवम पश्यत। हरे कृष्ण इष्टां भोगनिवो देवाः दास्यन्ते यज्ञपापिताः तैरत्तान प्रदेभ्यहं यो भुङ्क्ते स्तेन एव सः। यज्ञशिष्टसनः सन्तः मुच्यन्ते सर्वकिल्बिषैः पुञ्जते ते त्विकं पापाः ये पचन्त्यात्मकारणात्। अन्नात् भवन्ति भूतानि पर्जन्नातन्न सम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे परिष्ठितम् एवं परिष्ठितं चक्रं नानुवर्तयति हयः। अङ्गायुरिन्द्रिया रामो योगं लोकं पार्थ स जीवति। यस्त्वात्मा रतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चित्तर्तव्यपाश्रयः। तस्मादसक्ता सततं कार्यं कर्म समाचर असक्तो ह्याचरं कर्म परमाप्नोति पुरुषः। कर्म नैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठः तत्तदेव तरो जनः स्वयत् प्रमाणं कुरुते लोकस्तदनुवर्तते।
नामि पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यम् वर्त एव च कर्मणि यद्यहं न वर्तेयम् जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्यः पार्थ सर्वशः उत्सीदेयुरिमे लोकः न कुर्यां कर्म चेदहम् संकरस्य च कर्तस्याम् उपहन्यामि माः प्रजाः सक्ताः कर्मण्य विद्वांसः यता कुर्वन्ति भारत कुर्याद्विद्वांस्तता सक्तः सिकीशल्लोकसङ्ग्रहम् हरे कृष्ण न बुद्धिभेदं जनयेद् अज्ञानं कर्म संगिनं जोषयेत् सर्वकर्माणि विद्वान् युक्त समाचरन् प्रकृते क्रियमानानि गुणै कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मा विभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मषु तान् कृष्णविदो मन्दान् कृष्णविन्ना विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याद्यात्मचेतसः निराशर्निर्ममो भूत्वा युत्यस्वाविगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो अनसूयन्तः मुच्यन्ते तेऽपि कर्मभिः हरे कृष्ण ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूरांस्तान् निद्धिनष्टान चेतसः सदृशं चेष्टते त्वस्या प्रकृते ज्ञानवानपि प्रकृतिं याति भूतानि निग्रहा किं करिष्यति इन्द्रियस्येन्द्रियस्यादे रागद्वेषव्यवस्थितौ तयोर्नवशमागच्छे तौ यस्य परिपन्थिना श्रेया स्वधर्म विगुणा परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेया परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापां सरति पूरुष अनिच्छन्नपि वर्ष्णेय फलदिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष राजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनाम् इहि वैरिणाम् धूमेनाभ्रियते वह्निर्यथा दर्शो मलेन च यतोल्बेनावृतो गर्भः स्तथा तेरेदमावृतम् आवृतं घ्राणमेतेन घ्राणिनो नित्यवैरिणं कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनो बुद्धिरस्य दिष्टानमुच्यते एतेर्विमोहयत्येष ज्ञानमावृत्य दैहिनम् तस्मत्त्वमिन्द्रियाण्यादौ नियम्य परतश्चप पाप्मानं प्रचह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मानसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धिः परं बुद्ध्वा संस्तुत्यात्मानमात्मना च हि शत्रुं महाबाहो कामरूपं दुरासदम्।